स्वार्थे तात्पर्यं नास्ति उपासना विधि शेषः सत्यकामः सत्यसंकल्पः इत्यादि वाक्यं
तत्र स्वार्थे दात्व्यं नास्ति परन्तु अतत्परत्वं वर्तते अतत्परत्वं वर्तते स्वार्थे दात्व्यं नास्ति इत्यतः तैः वाक्यैः तत्र गुणाधिकं न बोध्यते प्रत्यकामत्वादिकं न बोध्यते तत्र तत्र दृष्टान्तः दीयते तत्र पयसा आत्मोत्तरं जुहोति इति विधिः तत्र जत्र जत्रयवाग्वा वा जुहुयात् गवीर्मयवाग्वा वा जुहुयात् इति शब्दिः तत्र कस्य विधानं तत्र कस्य वा विधानं कस्य वा अर्थवादत्वम् इति विचारः क्रियते अस्मिन् अधिकरणे तत्र प्रथमतः एवं पूर्वपक्षः भवति विधायकप्रत्ययश्रवणं तावत् उभयत्र वर्तते पयसाग्निहोत्रं जुहोति इत्यत्रापि वर्तते जत्रेवाग्वा वा जुहुयात् गवीर्मयवाग्वा वा जुहुयात् इत्यत्र उभयत्रापि विधायकप्रत्ययश्रवणं वर्तते इत्यतः उभयत्रापि विधानम् उभयत्रापि विधाने तत्र विधायकप्रत्ययश्रवणेन विधाने तत्र अनन्तरं निन्दावाचकं वाक्यं वर्तते अनावृतमपि जत्रश्च कविजुगाश्च इति निन्दावाचकवाक्येन अस्य निन्दां नानात् निन्दा कृता इत्यतः अस्य अनाहुतित्वं ज्ञायते आहुतित्वं नास्ति जद्लयवाग्वाः गवीतुकयवाग्वाः आहुतित्वं नास्ति तथा च किं भवति इदानीं तत्र विकल्पः सिद्धति जत्तिलगवीतुकयवाग्भोः इति एकस्मिन् स्थाने वयसः तयोः विकल्पः प्रतीयते तथा जर्तिलाः इति वाक्यम् अनुसन्धाय केवलं पैसा जुहोति अधिक्षीरेण जुहोति गवीयुद्धुकयवाग्वा जुहुयात् इति वा शब्देव अस्ति तत्र अतः तत्र विकल्पः इति प्रश्ने न तत्र विकल्पः तेन सह विकल्पो न कुतः चिन्ता जत्रगमीतुकयवागोः अपि विधानं पयसः अपि विधानम् इति चेत् उत्पत्तिशिष्टत्वं द्वयोः वर्तते इत्यतः समुचित्य एवम् उत्पत्तिवाक्ये उत्पत्तिवाक्ये उत्पन्नशिष्टं चेत् भवदुक्तरीत्या तत्र विकल्पः भवति उत्पन्नशिष्टं सर्ववाक्यसन्दर्भेण तत्र जत्रेवाहु गवीतुकयवाहु होमः अथवा पयः पयो होमः अन्यः एक एव होमः एक एव समुचित्य पयसः चन्द्रयवाग्वाः गवीर्यवाग्वाः समुचित्यसाधनं ज्ञायते उत्पत्तिशिष्टत्वात् भवत्य दग्नापयसा इत्यत्र तावत् उत्पन्नशिष्टत्वं वर्तते इत्यतः तत्र विकल्पः सम्पूर्णम् इदानीं सन्दिग्धं वर्तते अर्थवादो वा विधिर्वा इति प्रथमतः एवं उपनिषिष्टत्वादेव स्वयमेव विकल्पः सिद्ध्यति निन्दा अथवादेव कथं विकल्पसाधितः एवं वक्तव्यमासीत् निन्दावाक्येन अस्य अनाहुतित्वमेव ज्ञायते विकल्पो न विकल्पः स्यात् अपि च एकस्य निन्दा अस्ति अपरस्य नास्ति कथं विकल्पः तत्रापि स्वीक्रियते चेदपि न भवति किमपि भवति ಮುಚ್ಚ ಮಾಡಬೇಕು.
ವಿಕಲ್ಪ ಮುಂಚೆ ಸಾಧನೆ ಮಾಡಿ ಆಮೇಲೆ ನಿಂದ ಹೇಳಿ. ಅನಂತರ ವಯಸ್ಸ ವಿಧಾನ ತಯ ವಸ್ತುತಃ
ग्राम्यान् पशून् स्वस्ति इति निन्दा वर्तते अतः पशुहिंसा नकार्या जटिलगमीतिकयवाग्वा उपमः कर्तव्यः सोऽपि निन्दितः सोऽपि निन्दितः अनन्तरं पयसः विधानं तथा च तत्र अन्यस्य निन्दया तत्र एवमेव तत्र पशुहिंसा पशुपेक्षया प्रशस्तं प्रशस्तः जटिलगमीति यवागु तदपेक्षया प्रशस्ततरं पयः प्रशस्ततरं पयः इति बोधनार्थम् अत्र विधिः अस्ति चेदपि सङ्गतौ भवति वस्तुतः विधिः नास्त्येव वाशब्दश्रवणात् प्रतिबध्यते तत्र वाशब्दश्रवणेन कथं विधिशक्ति प्रतिबद्धः इत्युक्ते तत्र उच्यते तत्र दृष्टान्तः दीयते विषमपि वा भुङ्क्ष्वा न परान्नम् इत्यत्र विषभक्षणे विधानं नास्ति वा भुङ्क्ष्वा इत्यत्र वाशब्दश्रवणेन विषक्ति प्रतिबध्यते परान्न भोजनं न कर्तव्यम् इत्यत्र तात्पर्यमेव न तु विषभक्षणे तात्पर्यम् इत्यतः वस्तुतः विधिरपि नास्ति अतः किञ्जातम् इदानीम् अस्य किञ्जातम् इदानीं विधित्वं नास्ति अस्य अर्थवादत्वमेव कस्य अर्थवादत्वम् इत्युक्ते पयोविधेः एव अयम् अर्थवादः पयोविधः पयोविधेः एव अर्थवादः इत्यतः अस्य स्वार्थे तात्पर्यं नास्ति स्वार्थे तात्पर्यं नास्ति पयोविधिः स्थावकः इति यथा वा तत्र अङ्गीकृतं तद्वदेव उपासनाविधेः शेषभूत वाक्यानि तदेव पयोविधिः तत्र विधाय तत्र विधिप्रत्ययश्रवणेपि विधायकत्वं न स्वीकृतं स्वार्थत्यागः कृतः किमर्थमित्युक्ते अन्यशेषत्वः दाशान्तिकेपि तत्र सत्यकामसङ्कल्पादीनां तत्र श्रवणेपि तत्र तात्पर्यं नास्ति अर्थवादे विधिवाचकशब्दः यत्र श्रूयते अर्थवादादिकरणे तथा नास्ति अर्थवादादिकरणे विधिवाचकशब्दो नास्ति अर्थवादेषु अत्र तत्र वस्तुतः तत्र लट्श्रवणम् अस्ति तत्र विधिवन्याधिकरणे औरो भवति इति लट्श्रवणमस्ति अत्र साक्षात् विधायकप्रत्यक्ष विधायकप्रत्यक्षमस्ति सः अत्र लाभः तत्र गौरव न तत्र लट्श्रवणमस्ति खलु तत्र उन्नीयते परन्तु अत्र साक्षात्तया श्रवणमस्ति खलु इत्यतः दुह्यादिति श्रवणमस्ति इत्यतः इदं स्वीकरोति कुतः इति वदामः अपूर्वत्वात् सत्यकामत्वादीनाम् अपूर्वत्वात् तत्र तात्पर्यं भवेत् इति न्यायमन्त्रि उक्तं सत्यकामत्वादिकं न ज्ञातम् अतः अपूर्वत्वमस्ति अपूर्वत्वात् इदमेवं स्वीकृतं खलु अतः अपूर्वत्वे अन्यशेषस्य अन्यशेषविषयस्य तत्र तात्पर्यं नास्ति एतदर्थम् इदमधिकरणं गृहीतं तेन किञ्च एतदनन्तरं शास्त्रं प्राप्तस्य न शास्त्रेण सर्वथा निषेधः अत एव विकल्पः नाशयं नीते इत्यादिस्थलेषु स्वीकृत्य तत्र उदिते जुहोति अनुदिते जुहोति रात्रात्रे षोडशं गृह्णाति न तो पशुः करोति इत्येतद् अधिकरणत्रयञ्च अस्माभिरुपात्तं तत्र अपवादः इदम् अधिकरणं तदर्थं तेन न स्वीकृतं वस्तुगति पश्यन्तु न तो पशुः करोति इत्यस्य इदम् अयम् अपवादः न तो पशुः करोति इत्यस्य अधिकरणे किमुक्तम् इति चेत् श्रूयतम् Thank you.
दशमूर्णमास प्रकरणे श्रूयते मतो पशु आज्यभागो पशु न करोति इति श्रूयते। आज्यभागो पशु न प्राप्तो प्रकृतिवत् विकृति कर्तव्या इति चोदनेन खलु विकृतो प्राप्तिः, परन्तु प्रकृतिवत् विकृतिः इत्यस्मिन् विषये आज्यभागो पशु न प्राप्तो अथापि तत्र निषिध्यते। अत्र कुत्र दर्शपूर्णमास प्रकरणे निषिध्यते इदं न तौ पशु आज्यभागो प्रकृत्या श्रूयते न तौ पशु करोति इति। तर्हि इदं अयं संशयसम्पन्नः अप्राप्तस्य कथं निषेधः इति। तर्हि प्राप्तिप्रसरं निषेधः कर्तव्यः, प्राप्तिश्च अन्यथा अनुपपन्नः शास्त्रेणैव कर्तव्यः, कर्तव्या प्राप्तिः, तर्हि कल्पः इति अङ्गीकृतम्। अस्य अपवादः क्रियते स्वाध्यतात्पर्यं नास्ति परन्तु तथा नास्ति सत्यर्थसारे विवेकस्वामिभिः तत्र किञ्चित् समाधानं दत्तं। किमित्युक्ते तत्र एवम् अन्यशेषस्य तत्र नास्ति इति उच्यते चेत् भवतामेव बाधकं भवति इति। तत्र विज्ञानं ब्रह्म चेत् वेद इति अस्ति, विज्ञानं ब्रह्म चेत् तत्र ब्रह्मविदाप्नोति परम् इति वाक्यं, ब्रह्मविदाप्नोति परम् इति फलसाधनीभूत ब्रह्मवेदनविधायकं वाक्यम्, ब्रह्मवेदन ब्रह्मविदाप्नोति परम् इति फलसाधनीभूत ब्रह्मवेदनविधायकं वाक्यं, तस्य शेषः भवति विज्ञानं ब्रह्मचेद्वेद इति। तत्र विज्ञानं ब्रह्मचेद्वेद इत्यत्र इत्यस्य अन्यशेषत्वेन स्वार्थे तात्पर्यं नास्ति इति भवता उच्यते चेत् तदानीं विज्ञानादिरूपत्वं ज्ञानरूपत्वं तत्र ब्रह्मणः न स्यात्। सत्यज्ञानानन्दं ब्रह्म इति तत्र सत्यस्वरूपत्वं तत्र ज्ञानस्वरूपत्वम् उच्यते ब्रह्मणः, तत्र न स्यात् भवदिष्टं न स्यात् एवं तथा तदपि न सिद्धिः तत्र तत्र पुनः शङ्कं क्रियते तैः तत्र तत्र विज्ञानं ब्रह्म चेत् तत्र ब्रह्मविदाप्नोति परम् इत्यस्य विदित्वमस्ति वा अत्र अत्र किमुक्तं विधिशेषस्य स्वार्थतात्पर्यं नास्ति इति उक्तं, तर्हि अस्य विधि अस्य विदित्वमस्ति वा किमुक्तम् अद्वैतसिद्धौ अपूर्वत्वेपि अन्यशेषस्य अतत्परत्वदर्शनमुक्तं, यत्र यत्र अपूर्वत्वेपि अन्यशेषस्य अन्यशेषत्वं तत्र तत्र अतात्पर्यम् इति नास्ति नियमः, क्वचित् अपूर्वत्वेपि अन्यशेषस्य अतत्परत्वं दत्तं तावत् यतः तत्र दृष्टान्तः जत्रिलावद्भावः इति तरण्यमण्डलं नास्ति, अत एव इदं मया एतत् प्रति उपार्थं मया दत्तमिदम् इदमधिगमनं वदतु इति वस्तुगत्य अत्र अत्र श्रीरत्व श्रवणं कर्तव्यम्। तत्र किमपि अनन्तरं न तु पशौ कर्तुं मुख्यं प्रमेयं वक्तव्यमासीत् अतः मया स्वीकृतं, न तु पशौ करोति इति एतत् प्रसज्य अद्वैतसिद्धिकार्याणि किमुक्तं पशुप्रकरणेपि इदमस्ति इति, वस्तुगत्या इदं दशमोषपौर्णमासप्रकरणे एव विद्यते न तु पशौ करोति इति। तथैव शास्त्रदीपिका तन्त्ररत्नादि समग्रग्रन्थेषु विद्यते, परन्तु सः पशुप्रकरणस्थम् इति स्वीकृत्य तत्र पशुप्रकरणस्थत्वात् तत्र विकल्पः एकवाक्यता लभ्यते, एकवाक्यता लभ्यते इति प्रतिषेधार्थत्वेन विकल्पः इति तेन स्वीकृतः, परन्तु सः वदति अयं व्यवस्थितविकल्पः विकल्प एव न, परन्तु शास्त्रदीपिकादिषु तथा विकल्पः स्वीकृतः खलु इति चेत् तेन उक्तं वर्षत्रिकाकारेण तत्र उक्तं
त्वया वराकेण इदं न ज्ञायते किन्तु स्वतः साक्षात् अर्थप्रमेयान् यः पश्यति नाम तत्र वाक्यान् यः स्वयमेव पश्यति तस्य इदं ज्ञायते ब्रह्ममधुसूदनसरस्वती सा वेत्तिपालं सरस्वत्याः इत्यादि श्लोकमुक्तं श्लोकः उक्तः तत्र अयं विषमो भवति तस्य प्रसङ्गे श्रौतकल्पसूत्रेषु वस्तुगत्या जन्तिरेवाद्वाचुयात् गवीतुकयमात्मात्मजुहयात् इत्यस्य विकल्पाः उक्ताः श्रौतसूत्रे साक्षात् भाष्ये अपि कः विकल्पः इति चेत् एतेषां सर्वेषां विकल्पः यदि तत् अत्र शास्त्रदीपिका एवं तन्त्रज्ञान स्वीकारः अनेन कृतः तत्र परित्यक्तः वस्तुगत्या अत्रापि अस्वीकारे हेतुरस्ति परन्तु सः तं स्वीकरोति इति एतद् वैषम्यप्रदर्शनार्थं मया आनीतं एवञ्च कल्पसूत्रादिषु एतशास्त्रदीपिका अधिकरणन्यायविरुद्धः अभिप्रायः स्वीकृतः विकल्पः स्वीकृतः वस्तुगत्या विकल्पमेव स्वीकृतः यदि विकल्पः स्वीकृतः तर्हि अपूर्वत्वे बहुत्र अस्ति बहुत्र अस्ति अस्तु प्रकृते तु तथा अस्ति प्रकृते तथा विद्यमानः किं जातं चेत् वस्तुगत्या विकल्पेन आपादनं दत्तं तरङ्गिने नास्ति न्याये किं कः विषयः वस्तुगत्या तत्र विकल्पः अस्ति प्रयोगेपि अस्ति न्यायसूत्रेपि अस्ति सर्वत्र विरुद्धः सञ्जातः किल तस्य किं समाधानः स्वार्थतात्पर्यमस्ति यदि शास्त्र यदि रतो पशो करोति इत्यत्र शास्त्रदीपिकाकारः भ्रान्तः तर्हि अत्रापि भ्रान्तः यदि तत्र भ्रान्तः अत्र न भ्रान्तः तर्हि तथा न भ्रान्तः समीचीनः सर्वेषां विकल्पः वस्तुगत्या प्रयोगेपि विकल्पः अनुस्रियते शास्त्रप्राप्तत्वं तत्र सर्वदा बाधो नयुज्यते प्रकृते अपि शास्त्रप्राप्तं सत्यकामत्वम् अपूर्वत्वं च अस्ति तत्र श्रूयतां शास्त्रं प्राप्तम् अपूर्वत्वं च अस्ति अतः शास्त्रेण सर्वथा निषेधः न उपपद्यते अतः विकल्पः वक्तव्यः अथवा गुणासुताः स्वीकार्य प्राप्तस्य निषेधः इति नोक्तः स्वार्थे तात्पर्यं नास्ति उपासनायां तात्पर्यमस्ति समाधानम् अन्यत्र अस्ति कुत्र इत्युक्ते केवलो निर्गुणश्च इत्यनेन निषेधः क्रियते चेत् तदानीं समाधानं भवति केवलो निर्गुणश्च इति निषेधेन सत्यकामादीनां निषेधः यदा क्रियते तदा इदानीं समाधानं एवञ्च प्रतिषेधस्य विद्यमानत्वात् नास्ति भो
सर्वदा व्यस्तः निर्गुणश्चस्य सत्यकामादीनां निषेधकत्वं यदा उच्यते तदानीं समाधानं दत्तं ततो प्रसन्नमिति इत्यादिकं समाधानं दत्तम्। इदानीम् उपासनाविशेषस्य स्वार्थे तात्पर्यमस्ति वा नास्ति वा इत्येव विचारः क्रियते। स्वार्थे तात्पर्यं नास्ति इति तैः उक्तम्। तत्र समाधानमिदं न भवति। अत्र समाधानं प्रतिबन्ध आकारमेव सत्यकामत्वं वाक्येन प्राप्तं निर्गुणत्वं च एकेन वाक्येन प्राप्तं इति श्रुतम् इति अनयोः विरोधे कस्य अर्थस्य गौणार्थस्वीकारः कर्तव्यः। कुतः विकल्पस्य असम्भवात् वस्तु वस्तुनि नहि वस्तुनि विकल्पः अतः अत्र गौणार्थत्वं स्वीकार्यम्। अतः अर्थतः इदम् उक्तमिति चेत् शास्त्रप्राप्तस्य न शास्त्रेण निषेधः इति एतदर्थं मया अत्र समाधानं तत्र प्रश्नः कः आगतः इत्युक्ते उपासनाविशेषत्वा एतेषां स्वार्थे तात्पर्यं नास्ति अतः सप्तकामत्वादिगुणानां सिद्धिः न भवति इति सिद्धिकारणेन चित्तं तत्र अस्माभिः उक्तम् अपूर्वत्वात् सत्यकामत्वादिषु तात्पर्यं सिद्ध्यते अस्य वाक्यस्य इति उक्तं तेन च उपासनादिशेषत्वात् ताते तात्पर्यं नास्ति इति आपादितम्। दृष्टान्तोपि दत्तम् अपूर्वत्वे इदानीम् अस्य खण्डनं कथं कर्तव्यम् इत्युक्ते विशेषत्वेपि अंशेन तत्र तात्पर्यम् अङ्गीकर्तव्यमेव इति किञ्चित् उदाहरणं सर्वांशे तात्पर्यं न प्राशस्त्यपरमपि इदं वाक्यं सार्थे सार्थे तात्पर्यवत् भवति इति भवद्भिः आपृच्छतः अनन्तरं पश्यामः इत्यत्र इदम् एकं प्रमाणं प्रदर्शनीयम्। अत्र एवं कुत्रचित् चिन्तितमिति अहं न स्मरामि कुत्र इति परन्तु एवम् उच्यते यथा अक्ताशर्करा उपदधाति इति वाक्यमस्ति इदञ्च वाक्यं प्रस्तुतगत्या अञ्जनादिकं विधत्ते तत्र केन अञ्जनं कर्तव्यम् इति जिज्ञासायां तत्र तात्पर्यं नास्ति अञ्जनम् इदानीं केन कर्तव्यम् इति जिज्ञासा वस्तुगत्या अर्थवादवाक्यं प्राशस्तपरमेव तथापि नास्ति चेत् तर्हि अञ्जन इदानीम् अर्थवादबलात् अस्माभिः तत्र तेनैव अञ्जनं कर्तव्यम् इति साधयितुं न शक्यते। एवञ्च प्राशस्तपरमपि इदं वाक्यं स्वार्थे तात्पर्यवत् भवति इति निश्चेतुं च कुतः इत्युक्ते तत्र निष्प्रकारकोपासनायाः असम्भवा केनचित् रूपेण उपासना वक्तव्या केन रूपेण उपासना कर्तव्या इति तु अत्रापि आकाङ्क्षा वर्तते एव इति कृत्वा अवश्यम् अर्थवादवाक्यानाम् अनुसरणं कर्तव्यमेव। अतः उपासनानां किञ्चित् प्रकारक किञ्चित् विशेषक ज्ञानम् इत्येव खलु ध्यानं वा किञ्चित् कश्चन अत्र वर्णनीयः उपासना च नास्ति वैशिष्ट्यं केन बोधते केन अंशेन बोधितव्यं वैशिष्ट्यं तत्र विधायकप्रत्ययेन वा केन अंशेन बोधते इत्यत्र केन बोध्यते किं अञ्जनं कर्तव्यम् इति कुत्र तत्र स्तुतिः बोध्यते स्तुति अनुमीयते सिद्धान्तस्य सिद्धान्तस्तुतानस्ति यद्यपि कथं स्थितिः इति चेत् अत्र द्रव्यसामान्यं श्रूयते द्रव्यविशेषज्ञानं विना अत्र प्रवृत्तिर्थवाक्यार्थाश अपूर्व न सम्भवति द्रव्यविशेषापेक्षायाम् उचितं योग्यं सर्वम् उपस्थितं भवेत् तत्र विनिगमगतया इदम् अर्थवादवाक्यम् अर्थवादवाक्येन उपस्थापितं चेत् तत्पदं तत्र तत्पदार्थः अन्येत्य अभिप्रायो न शिक्षा
ಮುಖ್ಯವಾದ ವಿಶೇಷ ಪರ್ಯಮ ಸಾಧನ ಅಂಜನಕರ್ತವ್ಯಮಿತಿ ತತ್ರ ಹೃದಯ ತಾತ್ಪರ್ಯ ಅಸ್ತಿ ಸಮ್ಯಕ್ ಸಮ್ಯಕ್
ಕೃತೆ ಪ್ರವಚನ ವಿಧಿಸ್ತತ್ರ ಅನ್ವೀಯತೆ ನಮ್ಮ ಕೃತೇನ ಅಥವಾ ಉಪಾಸನಾ ವಿಧಿ ಪೂಜೆ
ಅನೇನ ಉಪಾಸನಾ ವಿಧೀಯತೆ ಇತಿ ಅಗ್ರೆ ಉಚ್ಯತೆ. ತತ್ರ ಪುನಃ ಪ್ರಶ್ನ ವಿಧಧಾತು ಉಪಾಸನಾ ಕರ್ತುಂ ಕುತ್ರ ಶ್ರುತಂ ಕುತ್ರ ದೃಷ್ಟಂ ಇತಿ ತತ್ರ ಸಮಾಧಾನ ದೀಯತೆ. ತತ್ರ ತದ್ದೇಹಾತ್ಮಾನ ಮನುವಿದ್ಯ ವದಂತ್ಯ ವದಂತನ್ಯಾ ಸತ್ಯಾನ್ ಕಾಮಾನ್ ತದಾತ್ಮ ತದಾತ್ಮಾನ ಮವೇತ್ ತದಾತ್ಮಾನ ಮವೇತ್ ಇತ್ಯಾದೌ ವಿಧಧಾತು ಉಪಾಸನಾರ್ಥಕತ್ವಂ ದೃಷ್ಟಂ. ಏವಂ ಅಸ್ತು ವಿಧಧಾತೋಃ ತದಾತ್ಮಾನ ಅನುವಿದ್ಯ ಅನುವಿದ್ಯ ಇತ್ಯತ್ರಾಪಿ ಉಪಾಸೀತ ಶಬ್ದೇವ ಅಸ್ತಿ. ಉಪಾಸನಾರ್ಥತ್ವಂ ನಾಂಗೀಕ್ರಿಯೇತ ಅಥಾಪಿ ಆತ್ಮಾ ಇತ್ಯೇವ ಉಪಾಸೀತ ಅಸ್ತಿ ಇತ್ಯೇವ ಉಪಲಬ್ಧವ್ಯಃ ಇತ್ಯಾದಿಷು ಉಪಾಸನಾರ್ಥಕ ಭವದ ಅಂಗೀಕೃತ ಆತ್ಮತ್ವಾದೀನ ವಿಷಯ ಅಪಿ ಉಪಾಸನಾ ಅತ್ರ ಪ್ರಚೋದಿತ ಅಸ್ತಿ. ನಾಸ್ತಿ ಆತ್ಮ ಇತಿ ಇತ್ಯಸ್ಯ ಖಲು ಆತ್ಮ ಇತ್ಯೇವ ಇತ್ಯಸ್ಯ ಖಲು ತತ್ರ ಕ್ಷೇಣೇವ ಮಾಸ್ತು ಆತ್ಮ ಇತ್ಯೇವ ಉಪಾಸಿತ ಇತ್ಯೇವ ಅಸ್ತಿ ಖಲು ತತ್ರ ನಾಂಗೀಕೃತ ಆತ್ಮತ್ವಂ